श्रीऋणहरगणेशस्तोत्रम् सृष्टियादो ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भूनां सम्यगर्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। हिरण्यकशिपवादीनां वधार्थे विष्णुनार्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। महिषस्य वधे देव्या गणनाथः प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितस्य छविसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। शशिनाकान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। पालनाय शौतपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। इदं ऋणहरिस्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठे नित्यं वर्षमेकं समाहितः दरिद्र्यादारुणान्मुक्तः कुबेरसम्पदं व्रजेत्। फण्डतोऽयं महामन्त्रः सार्धपञ्चदशाक्षरः। ॐ गणेश ऋणं छिन्दि वरेण्यं हुं नमः फट्। इमं मन्त्रं पठेदन्ते ततश्च शुचिभावनः 21 पुरश्चरणमीरितं सहस्रावृतनाथ सम्यक् षण्मासं प्रियतां व्रजेत्। बृहस्पतिशमो ज्ञाने धने धनपतिर्भवेत्। अस्य वायुतसङ्ख्याभिः पुरश्चरणमीरितं लक्ष्यमावृतनाथ सम्यक् वाञ्छितं फलमाप्नुयात्। भूतप्रेतपिशाचानां नाशनं स्मृतिमात्रतः सृष्टियादो ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भूनां सम्यगर्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। हिरण्यकशिपवादीनां वधार्थे विष्णुनार्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। महिषस्य वधे देव्या गणनाथः प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितस्य छविसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। शशिनाकान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। पालनाय शौतपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। इदं ऋणहरिस्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठे नित्यं वर्षमेकं समाहितः दरिद्र्यादारुणान्मुक्तः कुबेरसम्पदं व्रजेत्। फण्डतोऽयं महामन्त्रः सार्धपञ्चदशाक्षरः। ॐ गणेश ऋणं छिन्दि वरेण्यं हुं नमः फट्। इमं मन्त्रं पठेदन्ते ततश्च शुचिभावनः 21 पुरश्चरणमीरितं सहस्रावृतनाथ सम्यक् षण्मासं प्रियतां व्रजेत्। बृहस्पतिशमो ज्ञाने धने धनपतिर्भवेत्। अस्य वायुतसङ्ख्याभिः पुरश्चरणमीरितं लक्ष्यमावृतनाथ सम्यक् वाञ्छितं फलमाप्नुयात्। भूतप्रेतपिशाचानां नाशनं स्मृतिमात्रतः सृष्टियादो ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भूनां सम्यगर्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। हिरण्यकशिपवादीनां वधार्थे विष्णुनार्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। महिषस्य वधे देव्या गणनाथः प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वतीपुत्रः
ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितस्य छविसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। शशिनाकान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। पालनाय शौतपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। इदं ऋणहरिस्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठे नित्यं वर्षमेकं समाहितः दरिद्र्यादारुणान्मुक्तः कुबेरसम्पदं व्रजेत्। फण्डतोऽयं महामन्त्रः सार्धपञ्चदशाक्षरः। ॐ गणेश ऋणं छिन्दि वरेण्यं हुं नमः फट्। इमं मन्त्रं पठेदन्ते ततश्च शुचिभावनः 21 संख्याभिः पुरश्चरणमीरितं सहस्रावृतनाथ सम्यक् षण्मासं प्रियतां व्रजेत्। बृहस्पतिशमो ज्ञाने धने धनपतिर्भवेत्। अस्य वायुतसंख्याभिः पुरश्चरणमीरितं लक्ष्यमावृतनाथ सम्यक् वाञ्छितं फलमाप्नुयात्। भूतप्रेतपिशाचानां नाशनं स्मृतिमात्रतः सृष्टियादो ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भो नाम सम्यगर्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। हिरण्यकशिपवादीनां वधार्थे विष्णुनार्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। महिषस्य वधे देव्या गणनाथः प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितस्य छविसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। शशिनाकान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। पालनाय शौतपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। इदं ऋणहरिस्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठे नित्यं वर्षमेकं समाहितः दरिद्र्यादारुणान्मुक्तः कुबेरसम्पदं व्रजेत्। फण्डतोऽयं महामन्त्रः सार्धपञ्चदशाक्षरः। ॐ गणेश ऋणं छिन्दि वरेण्यं हुं नमः फट्। इमं मन्त्रं पठेदन्ते ततश्च शुचिभावनः 21 संख्याभिः पुरश्चरणमीरितं सहस्रावृतनाथ सम्यक् षण्मासं प्रियतां व्रजेत्। बृहस्पतिशमो ज्ञाने धने धनपतिर्भवेत्। अस्य वायुतसंख्याभिः पुरश्चरणमीरितं लक्ष्यमावृतनाथ सम्यक् वाञ्छितं फलमाप्नुयात्। भूतप्रेतपिशाचानां नाशनं स्मृतिमात्रतः सृष्टियादो ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भो नाम सम्यगर्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। हिरण्यकशिपवादीनां वधार्थे विष्णुनार्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। महिषस्य वधे देव्या गणनाथः प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितस्य छविसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। शशिनाकान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। पालनाय शौतपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। इदं ऋणहरिस्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठे नित्यं वर्षमेकं समाहितः दरिद्र्यादारुणान्मुक्तः कुबेरसम्पदं व्रजेत्। फण्डतोऽयं महामन्त्रः सार्धपञ्चदशाक्षरः।
ॐ गणेश ऋणं छिन्दी वरेण्यं हुं नमः फट् इमं मन्त्रं पठेदन्ते ततश्च शुचिभावनः एकविंशतिसङ्ख्याभिः पुरश्चरणमीरितं सहस्रावृतनात् सम्यक् क्षणमाशं प्रियतां व्रजेत् बृहस्पतिशमो ज्ञाने धने धनपतिर्भवेत् अस्य वायुतसङ्ख्याभिः पुरश्चरणमीरितं लक्ष्यमावृतनात् सम्यक् वाञ्छितं फलमाप्नुयात् भूतप्रेतपिशाचानां नाशनं स्मृतिमात्रतः सृष्टियादो ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे त्रिपुरस्य वधात् पूर्वं शम्भो नाम सम्यगर्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे हिरण्यकशिपवादीनां वधार्थे विष्णुनार्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे महिषस्य वधे देव्या गणनाथः प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे भास्करेण गणेशो हि पूजितस्य छविसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे शशिनाकान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे पालनाय शौतपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे इदं ऋणहरिस्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठे नित्यं वर्षमेकं समाहितः दरिद्र्यादारुणान्मुक्तः कुबेरसम्पदं व्रजेत् फण्डतोऽयं महामन्त्रः सार्धपञ्चदशाक्षरः ॐ गणेश ऋणं छिन्दी वरेण्यं हुं नमः फट् इमं मन्त्रं पठेदन्ते ततश्च शुचिभावनः एकविंशतिसङ्ख्याभिः पुरश्चरणमीरितं सहस्रावृतनात् सम्यक् क्षणमाशं प्रियतां व्रजेत् बृहस्पतिशमो ज्ञाने धने धनपतिर्भवेत् अस्य वायुतसङ्ख्याभिः पुरश्चरणमीरितं लक्ष्यमावृतनात् सम्यक् वाञ्छितं फलमाप्नुयात् भूतप्रेतपिशाचानां नाशनं स्मृतिमात्रतः सृष्टियादो ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे त्रिपुरस्य वधात् पूर्वं शम्भो नाम सम्यगर्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे हिरण्यकशिपवादीनां वधार्थे विष्णुनार्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे महिषस्य वधे देव्या गणनाथः प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे भास्करेण गणेशो हि पूजितस्य छविसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे शशिनाकान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे पालनाय शौतपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे इदं ऋणहरिस्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठे नित्यं वर्षमेकं समाहितः दरिद्र्यादारुणान्मुक्तः कुबेरसम्पदं व्रजेत् फण्डतोऽयं महामन्त्रः सार्धपञ्चदशाक्षरः ॐ गणेश ऋणं छिन्दी वरेण्यं हुं नमः फट् इमं मन्त्रं पठेदन्ते ततश्च शुचिभावनः एकविंशतिसङ्ख्याभिः पुरश्चरणमीरितं सहस्रावृतनात् सम्यक् क्षणमाशं प्रियतां व्रजेत् बृहस्पतिशमो ज्ञाने धने धनपतिर्भवेत् अस्य वायुतसङ्ख्याभिः पुरश्चरणमीरितं लक्ष्यमावृतनात् सम्यक् वाञ्छितं फलमाप्नुयात् भूतप्रेतपिशाचानां नाशनं स्मृतिमात्रतः सृष्टियादो ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे त्रिपुरस्य वधात् पूर्वं
शम्भूनां सम्यगर्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। हिरण्यकशिपवादीनां वधार्थे विष्णुनार्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। महिषस्य वधे देव्या गणनाथः प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितस्य छविसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। शशिनाकान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। पालनाय शौतपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। इदं ऋणहरिस्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठे नित्यं वर्षमेकं समाहितः दरिद्र्यादारुणान्मुक्तः कुबेरसम्पदं व्रजेत्। फण्डतोऽयं महामन्त्रः सार्धपञ्चदशाक्षरः। ॐ गणेश ऋणं छिन्दि वरेण्यं हुं नमः फट्। इमं मन्त्रं पठेदन्ते ततश्च शुचिभावनः 21 संख्याभिः पुरश्चरणमीरितं सहस्रावृतनात् सम्यक् षण्मासं प्रियतां व्रजेत्। बृहस्पतिशमो ज्ञाने धने धनपतिर्भवेत्। अस्य वायुतसंख्याभिः पुरश्चरणमीरितं लक्षमावृतनात् सम्यक् वाञ्छितं फलमाप्नुयात्। भूतप्रेतपिशाचानां नाशनं स्मृतिमात्रतः सृष्टियादो ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भूनां सम्यगर्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। हिरण्यकशिपवादीनां वधार्थे विष्णुनार्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। महिषस्य वधे देव्या गणनाथः प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितस्य छविसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। शशिनाकान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। पालनाय शौतपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। इदं ऋणहरिस्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठे नित्यं वर्षमेकं समाहितः दरिद्र्यादारुणान्मुक्तः कुबेरसम्पदं व्रजेत्। फण्डतोऽयं महामन्त्रः सार्धपञ्चदशाक्षरः। ॐ गणेश ऋणं छिन्दि वरेण्यं हुं नमः फट्। इमं मन्त्रं पठेदन्ते ततश्च शुचिभावनः 21 संख्याभिः पुरश्चरणमीरितं सहस्रावृतनात् सम्यक् षण्मासं प्रियतां व्रजेत्। बृहस्पतिशमो ज्ञाने धने धनपतिर्भवेत्। अस्य वायुतसंख्याभिः पुरश्चरणमीरितं लक्षमावृतनात् सम्यक् वाञ्छितं फलमाप्नुयात्। भूतप्रेतपिशाचानां नाशनं स्मृतिमात्रतः सृष्टियादो ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भूनां सम्यगर्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। हिरण्यकशिपवादीनां वधार्थे विष्णुनार्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। महिषस्य वधे देव्या गणनाथः प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितस्य छविसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। शशिनाकान्तिवृद्ध्यर्थं पूजितो गणनायकः
सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। पालनाय शौतपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। इदं ऋणहरिस्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठे नित्यं वर्षमेकं समाहितः। दरिद्र्यादारुणान्मुक्तः कुबेरसम्पदं व्रजेत्। फण्डतोऽयं महामन्त्रः सार्धपञ्चदशाक्षरः। ॐ गणेश ऋणं छिन्दि वरेण्यं हुं नमः फट्। इमं मन्त्रं पठेदन्ते ततश्च शुचिभावनः। 21 संख्याभिः पुरश्चरणमीरितं सहस्रावृतनात् सम्यक् क्षणमाशं प्रियतां व्रजेत्। बृहस्पतिशमो ज्ञाने धने धनपतिर्भवेत्। अस्य वायुतसंख्याभिः पुरश्चरणमीरितं लक्ष्यमावृतनात् सम्यक् वाञ्छितं फलमाप्नुयात्। भूतप्रेतपिशाचानां नाशनं स्मृतिमात्रतः। सृष्टियादो ब्रह्मणा सम्यक् पूजितः फलसिद्धये। सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भूनां सम्यगर्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। हिरण्यकशिपवादीनां वधार्थे विष्णुनार्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। महिषस्य वधे देव्या गणनाथः प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितस्य छविसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। शशिनाकान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। पालनाय शौतपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। इदं ऋणहरिस्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठे नित्यं वर्षमेकं समाहितः। दरिद्र्यादारुणान्मुक्तः कुबेरसम्पदं व्रजेत्। फण्डतोऽयं महामन्त्रः सार्धपञ्चदशाक्षरः। ॐ गणेश ऋणं छिन्दि वरेण्यं हुं नमः फट्। इमं मन्त्रं पठेदन्ते ततश्च शुचिभावनः। 21 संख्याभिः पुरश्चरणमीरितं सहस्रावृतनात् सम्यक् क्षणमाशं प्रियतां व्रजेत्। बृहस्पतिशमो ज्ञाने धने धनपतिर्भवेत्। अस्य वायुतसंख्याभिः पुरश्चरणमीरितं लक्ष्यमावृतनात् सम्यक् वाञ्छितं फलमाप्नुयात्। भूतप्रेतपिशाचानां नाशनं स्मृतिमात्रतः। इति श्री कृष्णयामलतन्त्रे उमामहेश्वरसंवादे ऋणहर गणेशस्तोत्रं सम्पूर्णम्। ॐ गङ्गणपते नमः।